श्री गणेश दुर्ग स्तोत्रम्। श्री गणेशाय नमः। प्राच्यां रक्षतु हेरम्बश्चाग्नेयामग्नितेजसः याम्यां लंबोदरो रक्षेन्नैऋत्यां पार्वतीसुतः। प्रतीच्यां वक्रतुण्डस्तु वायव्यां वरदः प्रभुः। उदीच्यां गणपः पातु ईशान्यामीशनन्दनः। ऊर्ध्वं रक्षेद्धूम्रवर्णो यद्हस्तात् पापनाशनः। एवं दश दिशो रक्षेत् सुमुखो विघ्ननायकः। हेरम्बस्य दुर्गमिदं त्रिकालं यः पठेन्नरः। ज्वरे च संकटे घोरे संग्रामे मुच्यते भयात्। इति श्री गणेश दुर्गस्तोत्रम् सम्पूर्णम्।